अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचे स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदी छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डौ गलं पातु त्विषां पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप्छन्दः श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ध्यानम् ॐ रथस्थं चिन्तयेद्भानु द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विश्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ता स्ववाहनः। गभस्तिहस्तो वृन्धश्च सर्वदेवनमस्कृतः। एकविंशतित्येष स्तव इष्टः सदा मम। श्री आरोग्यः करश्चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वेसन्ध्येस्तिमितोदये स्तोति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति समाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्रय कृष्णतनयं तत्रैवान्तर्धीयते। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुपछन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुसे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनि पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप्छन्दः, श्रीसूर्यो देवता। सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ध्यानम्। ॐ रथस्थं चिन्तयेद्भानु द्विभुजं रक्तवाससे। दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विश्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनः तापनः चैव शुचिः सप्ता स्ववाहनः। गभस्तिहस्तो वृन्धश्च सर्वदेवनमस्कृतः। एकविंशतित्येष स्तव इष्टः सदा मम। श्री आरोग्यः करश्चैव धनवृद्धियशस्करः। स्तवराजः इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्विसन्ध्येस्तिमितोदये। स्तोति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतं। एकजप्येन तत्सर्वं प्रणश्यति समाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च। बलिमन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च। अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे। पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः। आमन्त्रय कृष्णतनयं तत्रैवान्तर्धीयते। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ता स्ववाहनः। पूतात्मा निरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः, अनुष्टुप्छन्दः, आदित्यहृदयभूतो भगवान् ब्रह्मा देवता। निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप्छन्दः। श्रीसूर्यो देवता। सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ध्यानम्। ॐ रथस्थं चिन्तयेद्भानु द्विभुजं रक्तवाससे। दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विश्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनः तापनः चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो वृन्धश्च सर्वदेवनमस्कृतः। एकविंशतित्येष स्तव इष्टः सदा मम। श्री आरोग्यः करश्चैव धनवृद्धियशस्करः। स्तवराजः इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्विसन्ध्येस्तिमितोदये स्तोति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति समाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च। अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः। आमन्त्रय कृष्णतनयं तत्रैवान्तर्धीयते। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः। पूतात्मा निरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुप्छन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः। वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनि पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप्छन्दः, श्रीसूर्यो देवता। सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ध्यानम्। ॐ रथस्थं चिन्तयेद्भानु द्विभुजं रक्तवाससे। दाडिमी पुष्पसङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विश्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनः तापनः चैव शुचिः सप्ता स्ववाहनः। गभस्तिहस्तो वृन्धश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्टः सदा मम। श्री आरोग्यः करश्चैव धनवृद्धियशस्करः। स्तवराजः इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्विसन्ध्येस्तिमितोदये। स्तोति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतं। एकजप्येन तत्सर्वं प्रणश्यति समाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च। बलिमन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च। अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे। पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः। आमन्त्रय कृष्णतनयं तत्रैवान्तर्धीयते। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ता स्ववाहनः। पूतात्मा निरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः, अनुष्टुप्छन्दः, आदित्यहृदयभूतो भगवान् ब्रह्मा देवता। निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ। सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रीकृणि। उरु पातु सुरश्रेष्ठो जानुनि पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहयोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराजस्तोत्रस्य श्री वसिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता। सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ध्यानम्। ॐ रथस्थं चिन्तयेद्भानु द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्कासं पद्माधिभिः अलङ्कृतम्। ॐ विकर्तनो विश्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृन्धश्च सर्वदेवनमस्कृतः। एकविंशतित्येष स्तव इष्टः सदा मम। श्री आरोग्यः करश्चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वे सन्ध्येस्तिमितोदये स्तोति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति समाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवं उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्रय कृष्णतनयं तत्रैवान्तर्धीयते। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुप्छन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः। अग्निगर्भोदिते पुत्रः। शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।